कवचं वक्षे प्रहल्यादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसंपत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वनरसिंहं देवेशं हेमसिंहस्सनस्थितं विवृतास्यं त्रिनयनं शरदिन्दुसमप्रवं लक्ष्म्यालिङ्गितवामाङ्गं विभुतिर्भिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं श्रियासुशोभितो रस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससं इन्द्रादिसुरमौलिष्ठा स्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानं मुदान्वितं स्वरित्कमलसंवासं कृत्वा तु कवचं पठेत् नरसिंहो मे शिरः पातु लोकरक्ष्मात सम्भवः सर्वगोपीस्तम्भवासः फलं मे रक्षतु ध्वनिं नरसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नरहरिः मुनिवर्यस्तुतिप्रियः नासां मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्यादिपः पातु नरसिंहो रसना मम वक्त्रं पातिन्दुवदनः सदा प्रह्लादवन्दितः नरसिंहः पातु मे कण्ठं स्कन्दौ भूभरणान्तकृत् दिव्यास्त्रशोभितो भुजो नरसिंहः पातु मे भुजौ करौ मे देववरदो नरसिंहः पातु सर्वतः हृदयं योगि साध्याश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्षा वक्षकुक्षिविदारणः नाभिं मे पातु नरहरिः स्वनाभिब्रह्म संस्तुता ब्रह्मण्यकोटयः कट्यां यस्यौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक् उरुमनोभवः पातु जानुनीनररूपधृक् जङ्घे पातु धरा भारा हर्ता योऽसौ नृकेशरी सुरराजप्रदः पातु पादौ मे नरहरीश्वरा सहस्रशीर्षा पुरुषः पादौ मे सर्वशस्तनुम् महोग्रः पूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुदक्षिणेतु महाज्वालस्तु नैरतु पश्चिमे पातु सर्वेशो दिशि मे सर्वतो मुखः नरसिंहः पातु वायाव्यां सौम्यं भीषणविग्रहः ईशानां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयदः पातु मृत्युर्मृत्युर्नृकेशरी इदं नरसिंहकवचं प्रह्लादामुखमण्डितं भक्तिमान् यः पठे नित्यं सर्वपापैः प्रमुच्यते पुत्रवान् धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोति संशयं सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूमि अन्तरिक्ष दिव्याणां ग्रहाणां विनिवारणं वृश्चिकोरगसंभूता विशापहरणं परं ब्रह्मराक्षसयक्षाणां दुरुत्सारणकारणं भुजे वातालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्धेयुः कर्म सिद्धयः देवासुरमनुष्येषु स्वं स्वम् एव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पठे नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति द्वात्रिंशतिसहस्राणि पठे शुद्ध्यात्मभिर्नृभिः कवचस्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेन कृत्मभस्माभिमन्त्रणम् तिलकं विव्रियाद्यस्तु तस्य ग्रहभरं हरेत् त्रिवरं जपमानस्तु दत्तं वार्याभिमन्त्रय च प्रसयेद्यं नरं मन्त्रं नरसिंहध्यानमाचरेत् तस्य रोगाः प्रणश्यन्ति ये चाशु कुक्षिसम्भवः किमत्र बहुनोक्तेन नरसिंहशत्रिशो भवेत् मनसा चिन्तितं यत्तु सतच्चाप्नोति संशयम् गर्जन्तं गर्जयन्तं निजभुजपतलं स्फोटयन्तं हतन्तं दीप्यन्तं तापयन्तं दिवि भुविदिशितं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरन्तं वीक्षन्तं घूणयन्तं करणिकरा सतैः दिव्यसिंहं नमामि
इति श्री ब्रह्मांड पुराणे प्रल्हादोक्तम श्री नरसिंह कवचम संपूर्ण।